हरिः ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः 27तमं दिनम्। आदौ आत्मलक्षणानि प्रोक्तानि, ततः परम् अधुना अनात्मदृष्ट्या कथं शोकः न करणीयः इत्यत्र पुनः अग्रे त्रयः श्लोकाः भवन्ति। तान् श्लोकान् वयं क्रमशः पठामः। द्वितीयाध्यायस्य 26तमः श्लोकः। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अत्र पदच्छेदः। अथ च येनं नित्यजातं नित्यं वा मन्यसे मृतं तथा अपि त्वं महाबाहो न एवं शोचितुम् अर्हसि। तत्र सन्धिं पश्यामः चेत् चैनं, तत्र च एनं वृद्धिसन्धिः। पुनः तत्सर्वम् अत्र चैनं नित्यजातं नित्यं त्वं नैवं सर्वत्र अनुस्वारसन्धिः। पुनः तथापि तत्र सवर्णदीर्घसन्धिः। पुनः नैवं पुनः तत्र वृद्धिसन्धिः। शोचितुम् अर्हसि। अस्तु, इदानीं पदपरिचयं पश्यामः। अथ च, अथ इत्येतत् तस्य विवरणम् अग्रे पश्यामः। परन्तु अत्र येनम् इत्येतत् एतत् इत्यस्य द्वितीया एकवचनान्तं रूपम्। येनं नाम अत्र आत्मनः विशेषणम्। एनम् आत्मानं, दिस् आत्मा द्वितीया विभक्ति। अनन्तरं नित्यजातम्, अत्र नित्यं जातः इति तत्र विग्रहवाक्यं समस्तपदम्, अतः नित्यजातम्। पुनः नित्यं वा मन्यसे मृतम्। अस्तु, तथा अपि त्वं महाबाहो इत्यस्य सम्बोधनारूपं न एवं शोचितुम् अर्हसि। There's a typo, sorry about it. अस्तु, इदानीम् अन्वयं पश्यामः चेत्, हे महाबाहो, हे अर्जुन, येनम् आत्मानं त्वं मन्यसे. So we're thinking about this atma as what? Enam atmanam etadarsham manyase. कीदृशं? नित्यजातम् अथवा नित्यं मृतं वा मन्यसे एनम् आत्मानं त्वम् इति तत्र अन्वयः। सो कः अर्थः? तथापि त्वम् एवं शोचितुं न अर्हसि. So this part will complete. तथापि, even then, त्वम् एवं शोचितुं न अर्हसि. अत्र एतादृशं शोकं कर्तुं न शक्नोति, अथवा शोकस्य कारणं तव किमपि नास्ति इति तत्र तात्पर्यं. So there is no need to feel sorrow. तथापि, even then, even after what? So अथ च एनं नित्यजातं नित्यं वा मृतं मन्यसे. So here अथ च इत्यस्य विवरणं किञ्चित् ज्ञातव्यम्. अत्र अथ शब्दः, तस्य अर्थः बहुविधः वर्तते, परन्तु अत्र अथ शब्दस्य अर्थः, अथ शब्दस्य कार्यं द्वयमस्ति. अत्र एकम्, अत्र विषयपरिवर्तनम् इति एकः अर्थः. अत्र एतावत्पर्यन्तम् आत्मलक्षणानि प्रोक्तानि. इदानीं there is a change in the topic. So this, whatever we are discussing in this, that is not the continuation of the previous one. So here we are not talking about the Atma Lakshanam. That's Spashtikartam atra atha shabdaha. So there is a change in the topic. Tad ekam. Dvitiyam atacha iti prayogena abhyupetya vadaha atra uchyate. Abhyupetya vadaha nama. So this is abhyupagamaha iti uchyate. Abhyupagama nama suppose iti arthaha. Assume or suppose or in that case. So tatha arthaha. Atra kim vivaranam shastre katham uchyate chet
सिद्धान्तप्रस्थापनार्थं परपक्षस्य स्वीकारः अभ्युपेत्यवादः इति उच्यते. So just to establish our Siddhanta, temporarily taking the other Paksha's Vada and explaining our Siddhanta, that is actually called Abhyupagamaha. Abhyupagamaha nama temporarily just let us take whatever argument the other person says, let us take that argument, and even from that argument also it is not correct. So we are trying to establish our Siddhanta through their argument. So that is actually called as Abhyupagamaha or Abhyupetyavadaha iti uchyate. Ataha atacha ityanena atra Abhyupetyavadaha iti tatra tatparyam. So first one is atashabdena atra vishaya parivartanam jayate. So there is a change in the topic. And the second one is Abhyupetyavadaha atra uchyate iti tatra tatparyam. So atra Abhyupetyavadaha kaha iti chet. So what is the other Paksha's answer here? यदि अर्जुनः एवं चिन्तयति, अस्तु आत्मदृष्ट्या ते सर्वे नित्याः एव, परन्तु मम आत्मनि विश्वासः नास्ति, अथवा अनात्मदृष्ट्या ते सर्वे मरणं प्राप्नुवन्ति एव इति यदि चिन्तनं तादृशचिन्तनम् अर्जुने भवति, तदेव चिन्तनम् आश्रित्य तदानीमपि शोकः न करणीयः इति अत्र प्रस्थाप्यते. So even if you take they are all not atmas, they are all just shariram, te sarve kevalam shariravantah eva iti yadi vayam chintayamah, tadanimapi shokah na karaniyah iti atra upasthapyate. So we are just taking their though their argument is wrong, even if they say te kevalam sharirani eva iti yadi chintayamah, ते सर्वे आत्मा नास्ति शरीराणि एव इति वयं चिन्तयामः, अस्तु तदेव भवतु, तथापि अत्र शोकः न करणीयः इति अत्र उच्यते. अतः अत्र अभ्युपेत्यवादः अत्र वर्तते इति ज्ञेयम्. अतः अत्र कः विषयः अत्र उच्यते? प्रथमम् आत्मनि विश्वासः नास्ति इति केचन भवेत्, अथवा अनात्मदृष्ट्या ते सर्वे अपि शरीराणि एव, यदा शरीरं जायते ते जननं प्राप्नुवन्ति, यदि शरीरस्य नाशः भवति तदानीं ते मरणं अथवा मृत्युं प्राप्नुवन्ति इत्येतादृशी भावना केषाञ्चित् स्यात्. तादृशानां प्रति अयं श्लोकः अथवा इमे त्रयः श्लोकाः उच्यन्ते. So these three shlokas are for those people who don't believe in Atma or who believes the Shariram alone is Atma. So for them also there is no need to worry. So basically you can also say it's an Astikavadis also. So or anybody who doesn't have belief in the Shastra or any of them, they don't believe in the Punarjanma, for them also there is no need to feel shoka. So that's the tatparyam here, the next three shlokas. Ataha, so in the technical terms it is told as the dehatma drishtya api shokah na karaniyah iti atra uchyate. Purvam asmabhiः kim drishtam? Deha vyatirikta atma drishtya shokah na karaniyah iti asmabhiः purvam drishtam. Adhuna देहात्मदृष्ट्या अपि शोकः न करणीयः इति अत्र उच्यते. कथम् उच्यते इत्येतत् वयं पश्यामः. अथ च अत्र अभ्युपेत्यवादः, अयम् आत्मा नित्यं जातः, अयम् आत्मा नित्यं मृतः इति यदि भवान् चिन्तयति, तदानीमपि भवान् शोकः कर्तुम् अथवा शोकं कर्तुं न शक्नोति इति तत्र तात्पर्यम्. अत्र पुनः एषः आत्मा नित्यं जातः, एषः आत्मा नित्यं मृतः. अत्र नित्यशब्दस्य कः अर्थः इति पृच्छामः चेत्, अस्मिन् प्रसङ्गे नित्यशब्दस्य अर्थः द्विधा भवति. एकं पुनः पुनः इत्यस्मिन् अर्थे नित्यशब्दः, अथवा द्वितीयः अर्थः निश्चयेन
इत्यपि अर्थः तत्र भवति। अत्र वस्तुतः शाङ्करभाष्ये तत्र पुनः पुनः इत्यस्मिन्नेव अर्थे तत्र स्वीकृतम्, अतः तदेव वयं स्वीकुर्मः। अतः अत्र किम् उच्यते, एषः आत्मा नित्यं जातः नित्यं मृतः इति यदि भवता चिन्त्यते, तन्नाम एषः आत्मा यदि पुनः पुनः जायते पुनः पुनः म्रियते इति यदि चिन्त्यते तथापि शोकः न करणीयः इति तत्र तात्पर्यम्। तत्र पूर्वम् अस्माभिः किं दृष्टं, न जायते न म्रियते इति आत्मनः लक्षणम् उक्तम्। अत्र तद् वैपरीत्यम् अत्र उच्यते, पुनः पुनः जायते पुनः पुनः म्रियते, अथवा निश्चयेन जायते निश्चयेन म्रियते। अत्र देश वैपरीत्यं, that's why it is called abhyupetyavadah. So even if you think the Atma gets birth when the Shariram comes out and the Atma dies when Shariram destroyed, even if you think that aspect, you don't need to worry. So that's the Tatparyam. So the next shloka says why it is why we should not worry. Tatra nitya jatam ityatra nityam jatah ityeva tatra samasthapadam. अत्र नित्यम् इत्येतत् क्रियाविशेषणं भवति। क्रियाविशेषणं नाम पुनः पुनः तत् कार्यं प्रचलति इति तत्र अर्थः। अतः पुनः पुनः जातः भवति, तन्नाम पुनः पुनः जायते इति तत्र अर्थः। पुनः नित्यं वा मृतं, तत्र समस्तपदम्, अत्र नित्यमृतम् इत्यपि वक्तुं शक्नुमः। तत्र प्रायः छन्दसः कारणात् वा किमपि तत्र नित्यं मृतम् इति पृथक् लिखितम्। अत्रापि नित्यम् इत्येतत् पुनः क्रियाविशेषणं भवति। अतः पुनः पुनः म्रियते इति तत्र अर्थः गम्यते। भाष्यं पश्यामः चेत् अथ च इति अभ्युपगमार्थः अस्माभिः दृष्टम्। एनं प्रकृतात्मानं नित्यजातं लोकप्रसिद्ध्या प्रत्यनेकशरीरोत्पत्ति जातो जात इति मन्यसे। अत्र जातः जातः इति मन्यसे, तथा प्रति तत्तत् विनाशं नित्यं वा मन्यसे। मृतं मृतो मृत इति तत् इत्युक्ते मृतः मृतः इति तथा तथापि तथा अभावे अपि आत्मनि त्वं महाबाहो न एवं शोचितुम् अर्हसि। अत्र जन्मवतः नाशः नाशवतः जन्मश्च इत्येतौ अवश्यं भाविनौ इति तत्र तात्पर्यम्। So this is a final तात्पर्यम् here. So जन्मवतः नाशः नाशवतः जन्म च नित्यं भवति अवश्यं भवति एव इति तत्र तात्पर्यम्। नित्यं जातः तत्र क्रियाविशेषणरूपेण नित्यम् उपयुक्तः अस्ति। समस्तपदं विग्रहवाक्यं नित्यं जातः, तथा कः समासः महोदय? अत्र सुप् समासः इति उच्यते। सुप् समासः, एवम्। अस्तु महोदय, धन्यवादः। इदानीं मम अवगमनम् एवम् अस्ति, भवतः बोधनं श्रुत्वा त्रिविधा अस्ति आत्मज्ञानप्रकरणम्। इत्युक्ते आत्मा नित्यः, शोकः न करणीयः, शोकः न करणीयार्थं त्रिविधा अस्ति। अधर्मः विद्यते तर्हि धर्माधर्मविचारं कृत्वा कर्म करणीयं, शोकः न करणीयः द्वितीयमस्ति। इतोपि तृतीयं किम् अस्ति महोदय? अनात्मदृष्ट्या एव। प्रथमम् आत्मदृष्ट्या शोकः न करणीयः, यतः आत्मा नित्यः। आमां। द्वितीयम् अनात्मदृष्ट्या शोकः न करणीयः, यतः तत् जायते तत् म्रियते, तद्वयम् अग्रे पश्यामः। सो जायते म्रियते, अतः शोकः न। तृतीयम् अधर्मः इति मत्वा शोकः न करणीयः, यतः तत्र अयम् अधर्मः नास्ति इति अत्र अग्रे उच्यते। अत्र धर्मशास्त्रविषयः अग्रे भविष्यति। क्षत्रे धर्मं करणीयं, करणीयः क्षत्रे। अस्तु महोदय, धन्यवादः। अस्तु। Yeah, that is all for today. Thank you all for watching this video online. If you have any questions or feedback, you can post them in the comment section below. If you like this video, please like and share this video with others. धन्यवादः। वयं पुनः मिलिष्यामः।